प्रदादेशोऽयमस्ति भारतः नमन्ति ऋषयः देवाः भारताय तस्मै नमः हे मित्र पश्य तत्र विभिन्न वेशभूषाधारिणः जनाः अवलोक्यन्ते। हे न जानाति अद्य तु प्रजातन्त्रदिनं वर्तते। आम् तदर्थमेव सर्वे सम्भूय ध्वजवन्दनं करिष्यन्ति। सत्यमस्ति भोः, अस्माकं भारतदेशे यद्यपि विभिन्नधर्माः अनेके सम्प्रदायाः नानाभाषाः च विलसन्ति तथापि अत्र एकात्मता दृश्यते। अस्माकं संस्कारा एव तथा वर्तन्ते खलु। सङ्गच्छद्वं सम्बदद्वं सम्भोमनांसि जानताम्। अथ किं, सर्वे भवन्तु सुखिनः तथा च वसुदैव कुटुम्बकम् इति एकात्मभावना अस्मासु सदा वरिवर्ति, न तु अन्यत्र। अलं चर्चया भोः, आगच्छन्तु वयमपि तत्रैव ध्वजवन्दनाय गच्छामः। गणेशोत्सवः तु सर्वेषां सम्मेलनाय भवति, अतः वदतु अस्मद्गृहे के के आगच्छन्ति। अस्माकं परिचिता तु सर्वे एव, रीता, समीमा, कुकी, भास्करः इत्यादयः सर्वे एव आहतः। समीमा, कुकी इत्यादि मद्गृहे गणेशपूजार्थं नागच्छेयुः। नागच्छेयुः? किमर्थं न? ते मम मित्राणि। ते अस्माकं नियमान् न परिपालयन्ति, यतो धर्मभेदः तत्र। अयि, अस्मिन् देशे सर्वविधजनाः सन्ति, सर्वेषाम् उत्सवः अपि पृथक् पृथक् सन्ति। केचन दीपावलिं मन्यते, केचित् पोङ्गलः आचरन्ति, कदाचित् क्रिस्मस् इति, कश्चित् तु ईद् इति उत्सवम् आचरन्ते, परन्तु सर्वत्र ईश्वरपूजनमेव वर्तते। सत्यमेव, भवतु नाम ईश्वरस्य भिन्नं भिन्नं सम्बोधनम्। शक्ति तु एका एव नु? भवदीय वाक्येन मम स्मरणम् अभवत्। मयापि उपनिषदं पठितम् अस्ति, वाचारम्भणं विकारो नाम ध्येयम् इति। अस्तु, सर्वानावयतु वयं सर्वे एकीभूय गणेशं प्रार्थयामहे। सुसंस्कृतरूपान्वितं भवति सदा वै पुण्यप्रदम्। वदन्तु सर्वे, भारतः मम देशः, सर्वे भारतीयाः मे बान्धवाः। सर्वे भारतीयाः कथं बान्धवाः? नैव नैव, मम तु एक एव बन्धुः। शृणु, भारतमाता तु अस्मदीय माता अस्ति खलु, अतः अस्मिन् देशे ये जन्म प्राप्तवन्तः ते सर्वे तस्याः पुत्राः सन्ति। इदं तु अङ्गीक्रियते। अत्र त्रिपुरा, आसाम, ओडिशा, उत्तरप्रदेश, मध्यप्रदेश, महाराष्ट्रादीनि विभिन्नानि राज्यानि सन्ति। तत्र तत्र ये जन्म लभन्ते तेषां माता तत्तत् राज्यमेव अस्ति। तत्रत्या भाषा वा वेशभूषा वा परम्परा वेति विभिन्ना, तदा ते कथं बान्धवाः? भवतां विचाराः योग्याः एव, किन्तु तानि सर्वाणि राज्यानि भारते एव समाविष्टानि, अतः एका एव भूमिः। एवं चेत् किमर्थं परस्परभेदभावना दृश्यते? यथा अस्माकं हस्तस्य पञ्च अङ्गुल्याः न समानाः, परन्तु हस्तः तु एकस्य शरीरस्य अङ्गमस्ति, मतभेदाः सन्ति।
किन्तु सर्वे एकस्य देशस्य एव भागः। आचार्य अवगतम् अस्माभिः, वयं सर्वे बान्धवा एव। यथा एकैक बिन्दुना सृजनं हि सागरस्य, तथा भारतबन्धुना भारतत्वं भारतस्य। क्रीडाक्षेत्रे एकीभवनम्, उत्सवेषु सम्मेलनम्, स्त्रीरक्षणे अभेदत्वम्, संस्कृतिपालने अग्रगामित्वम्। अतः एव उच्यते एकभारतम् श्रेष्ठभारतम्, एकभारतम् श्रेष्ठभारतम्। भारतम् श्रेष्ठ भारतम्